शासनानशने अभि तस्मात् विराड जायत विराजो अतिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युग्म शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तः समिदकृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रदः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् यज्ञाः सर्वौदः वसागस्ताश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये